सर्वत्र गोविंद नाम संकीर्तन गोविंद गोविंद श्रीमद भागवत महापुराण तृतीय स्कंद चतुर्थ अध्याय उद्धव अत ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया विभ्रंशितज्ञाना दुरुक्तैर्मपस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसां निम्लोचति रवासीद्वेनूनां इव भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीम् उपस्पृश्य वृक्षमूलम् उपाविशते आहम चोप्तो बगवता प्रपन्नार्तिहरीन है बदरिंतवं प्रयाहिति वकोलं समजिहिर शुना अतः पीतदा विप्रेतम् जानन्ना हमरिंदम् है प्रस्टतो अन्बगमं वर्तुहु पाद विश्लेषणाक्षम है अध्याक्षम्य पतिं श्रीनिकेतं सरस्वत्यां कृतकेतम् अकेतनं श्यामावधातं विरजम् प्रशान्तारुणलोचनम्

तस्यानुरक्तस्य मुनिर्मुकुन्द प्रमोदभावानतन्दरस्य आशृण्वतो माम् अनुरागहास समीक्षया विश्रमय उवाच

आसादितस्ते मदनुग्रहो यत् यन्मा नृलोकान् रगवुत्सृजन्तम् दिष्ट्या ददृष्मान् विशतानुवृत्त्या पुरा मया प्रोक्तमजाय नाभ्ये पद्मे निषन्नाय ममाधिसर्गे परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति

सुधुर्लबो अर्थेशु चतुर्ष्वपी है ततः पिनागम प्रवर्णोमी बुमन बबत पदांबो जनिशेवनो उत्सुक भवस्यते दुर्गाश्रयो अथारी बयातपलायनम् कालात मनोयत प्रमदायुताश्रय है वातमंडली के किध्यति दीर्घिदामी है मन्त्रेषु मां वावुपहूय त्वम् अकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुग्धयिवा प्रमत्तः तन्नो मनोमोहयतीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भर्तः वदाञ्जसाय वृजिनं तरिम इत्यावेदित हार्ताय मह्यं स भगवान् परग आदिदेशारविन्दाक्षः आत्मनः परमां स्थितिं स एवमाराधितपादतीर्थाद् अधीततत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देवम् इगा गतो ोऽगं तद्धर्शनाह्लाद वियोगार्तियुत प्रभो गमिष्ये दयितं तस्य पदर्याश्रममण्डलं यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपो दीर्घं ते पाति लोकभावनौ श्रीशुकौ वाच इत्युद्धवादुपाकर्ण्यम् सुहृदा दुस्सह व्शमयत क्षता शोकमुत्ति बुध शत मगावतवर्षभ विश्रमद्य दुख्यम कृष्ण परिग्रहे विदुर उच म् परम् स्वात्मरः प्रकाशम् यदागयोगेश्वर ईश्वरसे वक्तुम् भवान् नो अर्हति यद्धि विष्णोः ृद्ध्या स्वभृद्यार्थकृतश्चरन्ती उद्धव उवाच ननु ते तत्व सम्राध्य ऋषिः कौशारवोन्ति मे साक्षाद्भगवताधिष्ठो मर्त्यलोकं जिहासता श्रीशुकवाच विदुरेन विश्वमूर्ते गुणकतया पुलिने प्लाप तो क्षण पुलिनेवसुस्ता स्तमुषिता उपगवेरिशा तदोगाते रजोवाच निधनमुपगु वृश्निभोजेशु आधितूतपयूतपेशु मुख्य तु कथमवशिष्ट उद्धवो यद् हरिरपि तत्यज आकृतिं त्र्यधीश श्रीशुक उवाच ब्रह्मशापापदेशेन संहृत्य स्वकुलं नूनं यक्ष्यन् अचिन्तयते अस्माल्लोकाद्वु परते मयि ज्ञानं मदाश्रयम् अर्हुद्धवये वाता सम्प्रत्यात्मवतां वरः नोद्धवोऽन्वपि मन्युनो यद्गुणैर्नार्दितः प्रभुः अतो मद्वयुनं लोकं ग्राहयन् इह तिष्ठतु एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रमम् आसाध्य हरिं जे समाधिना विदुरो वा श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपातदेहस्य धर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोध्वल कालिन्याः कतिभि सिद्ध अगोभिर्भर तर्षभः प्रापद्यत स्वसरितं यत्र मित्रा सुतो मुनिः ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संयितायाम् क तृतीय स्कंधी विदुर उद्धव संभादि चतुर्थो तो सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा